व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य सप्तमाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य येषां सूत्राणां विचारः जायमानो वर्तते। पाञ्चसूत्राणि सन्ति। ईच द्विवचने नाभ्यस्ताच्छतुः आच्छीनद्योर्नुम् शप् शनोर्नित्यं सावनडुहः अथ च दिव औत्। एतेषां सूत्राणाम् अद्य यथासमयं व्याख्यानं वयं करिष्यामः। तत्रादौ ईच द्विवचने एतद्विषये तावत् काशिकाकारः वदति द्विवचने परतः छन्दसि विषये अस्थ्यादीनाम् ईकारादेशः भवति स च उदात्तः भवति इति एतस्य सूत्रस्य अर्थः। यदा अत्र प्रयोगः वर्तते अक्षीते इन्द्रपिङ्गले कपीरिव, अत्र अक्षिशब्दः। अक्षिशब्दात् अत्र तावत् तत्र सुविभक्ति भवति, अक्षिसु इति भवति। अत्र अस्थितः सत्यक्षणामनमुदात्तः इति सूत्रेण सुविभक्ति परे अत्र अक्षिशब्दस्य अत्र अनगादेशस्य प्राप्तिर्भवति। तत्सूत्रं प्रवाद्य एतत्सूत्रं प्रवर्तते। सूत्रमिदं कथयति द्विवचने परतः, क्षमताम् अत्र द्विवचने परतः इत्युक्तं वर्तते। औ इति परे द्विवचने परतः छन्दसि विषये अस्थ्यादीनाम् ईकारादेशः भवति। अत्र ई इति आदेशः भवति। कस्य स्थाने अक्षिघटकस्य इकारस्य दीर्घ ईकारः भवति, तेन अक्षी ई इति भवति। यतो नपुंसकवाचक सूत्रेण औ इत्यस्थाने ई इति शी इति आदेशः भवति। संज्ञायां जातायाम् ई इति अवशिष्यते। तेन अक्षी ई इत्यवस्थायां सवर्णदीर्घे कृते सति अक्षी इति एव सिद्ध्यति। अत्र द्विवचने परतः भवति, अन्यत्र न भवति। तेन अक्षी अक्षी अक्षीणि इति स्यात्। एवम् अत्र एतस्य सूत्रस्य तत्र स्वरूपं वर्तते। अस्थ्यादिनां विकारादेशः भवति, स च उदात्तः, स उदात्तश्च भवति। सर्वत्र द्विवचने, न केवलम् औ इति। अक्षीते इन्द्र पिङ्गले कपीरिव। अतएव अत्र अपरमपि उदाहरणं दत्तं वर्तते। अक्षीभ्यां ते नासिकाभ्याम्। अत्र भ्यां विभक्तौ परेपि अक्षिघटकस्य इकारस्य स्थाने अत्र दीर्घ ईकारः भवति। तेन अक्षीभ्यां ते नासिकाभ्यां, न तु अक्षिभ्याम् इति भवति। अक्षी इत्यत्र नुम् परत्वात् ईकारेण बाध्यते। यद्यपि अत्र नपुंसकस्य झलजः इति नुमः प्राप्तिर्भवति, तत् नुमः प्रवाद्य अत्र ईकारस्य विधानमत्र भवति। कृते ईकारे पुनः नुमागमस्य प्राप्तिर्न जायते। कथमिति सकृद्गतो विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषायाः सत्त्वात् परिभाषानुसारेण अत्र पुनः नुमः प्रवृत्तिर्न जायते। एवम् अत्र विचारः तस्मिन् सूत्रे जातः। अधुना वयं तावत् भाष्यरीत्या वदामः। भाष्यकारः पृच्छति किम् उदाहरणम्।
किम् उदाहरणम् एतत् सूत्रस्य वर्तते। अत्र उदाहरणं प्रस्तौति अक्षीते इन्द्र पिङ्गले। अत्र अक्षणीते इन्द्र पिङ्गले एवं भवितव्यं, नुमः प्राप्तिर्भवति। अत्र तत्र नुमः प्रबाध्य अत्र ईकारादेशः भवति। नुमः प्रत्वात् बाधः सत्वात् पुनः नुमः प्रवृत्तिः न भवति, सकृतो विप्रसिद्धि तद्बाधितो इति रीत्या अक्षीते पिङ्गले। तदा उच्यते नैतदस्ति पूर्वसवर्णेनापि एतत् सिद्धम्। अर्थात् अत्र तु पूर्वसवर्णेनापि भवितुमर्हति। कथमिति? यथा अक्षि भवति औ इति भक्ति नपुंसकाचित्रेण औ शि इति आदेशः, अक्षि इ इति भवति। अर्थात् बाहुल्कात् तत्र नुम् वार्यते, तेन सवर्ण दीर्घे कृते पूर्वसवर्णयोः इति सूत्रेण दीर्घे पूर्वसवर्णयोः दीर्घः इति सूत्रेण दीर्घे कृते अक्षीते पिङ्गले इति भवितुमर्हति। तर्हि एतत् प्रयोजनं तेषां भवितुमर्हति। तदा उच्यते इदं तर्हि अक्षीभ्यां तेनासिकाभ्याम्, अत्र तु न भवितुमर्हति, अत्र अक्षिभ्याम् इति भवति। यतोहि तत्र नुम् भवति, तस्य लोपः भवति, तेन अक्षिभ्यां भवति। एवं रूपेण एतत् उदाहरणं भगवता भाष्यकारेण स्वीकृतम्। पुनः उच्यते इदं चाप्युदाहरणम् अक्षीते अक्षीते इन्द्र पिङ्गले इत्येतदपि उदाहरणं भवितुमर्हति। तदा उच्यते ननु तत्र भवता एव पूर्वं प्रोक्तं यत्र तु अत्र पूर्वसवर्णेनापि सिद्ध्यति, पूर्वसवर्णे दीर्घः इति सूत्रेण दीर्घः स्यात्, तेनापि सिद्धिः स्यात्। ननु चोक्तं पूर्वसवर्णेनापि तत्सिद्धम्, उच्यते न सिद्ध्यति। नुमा व्यवहितत्वात् पूर्वसवर्णः न प्राप्नोति, यतोहि नुमः व्यवधानं भवति। नुमः प्राप्तिस्तु स्यादेव नपुंसकस्य जलचः, यद्यपि छान्दसत्वात् तथा वारयितुं शक्यते, तदापि अत्र भाष्यकारः कथयति नुमविधानसामर्थ्यात् अत्र नुम् स्यादेव। अतः यदा नुम् स्यात् नुमः मध्ये व्यवधानं स्यात्, फलतः तत्र पूर्वसवर्णदीर्घस्य प्राप्तिः न भवितुमर्हति इति कृत्वा अत्र नुमः प्रबाध्य अत्र ईच द्विवचने इति सूत्रेण ईत्वे कृते सति सवर्णदीर्घे कृते सति च अत्र अक्षी इति अक्षीते इन्द्र पिङ्गले इति रूपं सिद्ध्यति। छन्दसि नपुंसकस्य पुंवद्भावः, छन्दसि नपुंसकस्य पुंवद्भावः भवति। छन्दसि नपुंसकस्य पुंवद्भावः वक्तव्यः। प्रश्नः भवति किमर्थं वक्तव्यः, किं प्रयोजनं तस्य वर्तते? तदा उच्यते मधोर्गृह्णामि मधोस्तृप्ता इवासते, एते प्रयोगः एवं भूतः दृश्यन्ते। तत्र मधुनः गृह्णामि मधुनस्तृप्ता एवं भवितव्यम्। तर्हि मधोः गृह्णामि मधोस्तृप्ता इवासते, एतेषां प्रयोगाणां सिद्धिः कथं भवितुमर्हति? अतः एतेषां प्रयोगाणां सिद्धये अत्र पुंवद्भावः करणीयः। सति पुंवद्भावे अत्र घेर् ङिति सूत्रेण दीर्घे गसिगसोश्च सूत्रेण पूर्वरूपे कृते सति मधोः इत्यस्य सिद्धिर्भवितुमर्हति। तदा उच्यते पुंवद्भावेन नुमः अनुवृत्तिः नुम निवृत्ते पूर्वसवर्णेन इव सिद्धम्। अर्थात् पुंवद्भावेन किं भवति? नुमः निवृत्तिः भवति, नुमः प्राप्तिर्न भवति। नुम निवृत्ते पूर्वसवर्णेन इव सिद्धम्। अत्र पूर्वसवर्णेन इव अत्र सिद्धि एतस्य भवितुमर्हति। तर्हि अत्र ईकार विधानस्य का आवश्यकता इति प्रश्नः जायते। उच्यते स्वरार्थः ईकारः प्रवर्तते, स्वरासस्तर्हि ईकारः कर्तव्यः। उदात्तस्वरः यथा स्यात् नपुंसकस्वरो मा भूत्, उदात्तस्वरः स्यात् नपुंसकस्वरः न स्यात्, एतदर्थमत्र वर्तते। ननु च पुंवद्भावातिदेशादेव स्वरो भविष्यति। यदा पुंवद्भावः स्यात् तर्हि पुंवद्भावादेव तत्र नपुंसकस्वरनिवृत्तिः स्यात्, पुंसरस्वात् तत्र। तर्हि किमर्थम् अत्र क्रियते? उच्यते अशक्यः पुंवद्भावातिदेशः स्वरे तन्त्रम् आश्रयितुम्। उच्यते अत्र तावत् एवं वर्तते पुंवद्भावातिदेशः स्वरे तन्त्रम् आश्रयितुम् अशक्यः। कथमिति? इह दोषः स्यात् मध्वस्मिन्नस्ति मधुर्मासः, अत्र न भवितुमर्हति।
अत्र तावत् एवं भवति। अत्र यदा नपुंसकत्वं स्यात् भवति तदा न विषयानि सन्तस्य इति सूत्रेण आद्यदात्तता भवति नपुंसकलिङ्गे। अन्यथा अन्यत्र सर्वत्र अन्तोदात्तता भवति। व्युत्पत्तिपक्षे तत्र अव्युत्पत्तिपक्ष एवम् अस्ति। व्युत्पत्तिपक्षे तु अशेः नित इति नित्यत्वात् आद्युदात्तता स्वयमेव सिद्ध्यति एवं वर्तते। अग्रे च अत्र उच्यते तावत् इहि दोषः स्यात् मध्वन्नस्मिन्नस्ति मधुर्मासः। अत्र प्रश्नः अव्युत्पत्तिपक्षे अत्र तावत् मध्वन्यस्मिन्नस्ति इति तत्र एतद्विषये तत्र चिन्तनं वर्तते। ननु च पुंवद्भावादेशात् स्वरः भविष्यति अशक्यः पुंवद्भावात् देशः स्वरे तन्त्रम् आश्रयितुम् इत्युक्तं वर्तते। तदा उच्यते इह च दोषः स्यात् कुत्र मध्वन्यस्मिन् अस्ति। मधु इत्यत्र तु नपुंसकलिङ्गत्वं, मधुर्मास इत्यत्र तु पुल्लिङ्गत्वं वर्तते। तो मधुर्मास इति विषये तत्र कैयटः कथयति मत्वर्थे मास तन्वोर्मधोर्य च इति यतः उत्पन्नस्य लुगकारे कार रेफाश्च वक्तव्या। अत्र अकार इकार रेफानां लोपः भवति इति लुकि कृते मासे पुंसि मधु शब्दः वर्तते। आद्युदात्तत्वं न स्यात् तस्य इत्तात्पर्यम्। तस्मात् यस्य अन्यत्र नपुंसकत्वं दृष्टं तस्य असत्यपि नपुंसकत्वे आद्युदात्तम् इष्यते इति तात्पर्यम्। इति पुंवद्भावेपि स्वर अनिवर्तनात् स्वरार्थः इकारः विधेयः इति तत्र भाष्यकारस्य कथनस्य आशयः इति कैयटः वदति। अत्र प्रश्नः भवति भवतु नाम अत्र पुंवद्भावः वक्तव्यो वा न वा वक्तव्यः, किं करणीयम् अत्र। स तर्हि पुंवद्भावो वक्तव्यः उच्यते न वक्तव्यः। तर्हि कथम् अत्र ज्ञानं स्यात्। तत्र उच्यते इतः पूर्वं यत् सूत्रं वर्तते तृतीयादिषु भाषित पुंस्कं पुंवद्गालवस्य तस्मादेव सूत्रात् अत्र भाषित पुंस्कं पुंवद्गालवस्य इति पुंवद् इत्यस्य तत्र तावत् अनुवृत्तिर्भवति। तो तेन वाक्यभेदेन तस्य सम्बन्धः भवति। तत्र अर्थः स्यात् अत्र एतस्य सूत्रस्य द्विवचने परे अस्थ्यादीनाम् ईत्वं भवति पुंवत् भावश्च भवति। छन्दसि नपुंसकं पुंवत् इत्येव रूपेण वाक्यम् अत्र जायते। तो एवं तत्र वाक्यस्य स्वरूपं स्यात् छन्दसि नपुंसकं पुंवत् इत्येकं वाक्यम्। अक्ष्यादीनां छन्दस् द्विवचन ईकारः भवति इति द्वितीयं वाक्यम् एतस्य भवति। तो इत्थम् एतस्य सूत्रस्य व्याख्यानं भवता भाष्यकारेण विहितम्। अग्रे तावत् सूत्रं वर्तते नाभ्यस्ताच्छतुः। एतस्य सूत्रस्य अर्थः अर्थं वदति तावत् काशिकाकारः अभ्यस्तात् अंगात्, अर्थात यस्य अंगस्य अभ्यस्त इति संज्ञा वर्तते। तस्मात् उत्तरस्य शतुः शत्रुप्रत्ययस्य नुम् न भवति। यथा अत्र दा धातुः वर्तते दुदाय दाने, तस्मात् धातुः अत्र शत्रुप्रत्ययः। लटः शत्रुशाना प्रथमे समानाधिकरणे अत्र दा धातोः पूर्वं लट् प्रत्ययः लटः स्थाने अत्र शत्रुप्रत्ययः भवति। तेन दा शत्र् इति भवति। शत्रुषकारस्य संज्ञायां जातायां शित्वा सार्वधातुक संज्ञायां च जातायाम् अत्र किं भवति, अत्र शप प्रत्ययः भवति। शपः तावत् अत्र जुहोत्यादिभ्यः श्लू इत्यनेन श्लू भवति। फलतः अत्र श्लौ इति सूत्रेण अत्र द्वितीये कृते दादा ददा अत् इति भवति। आतुलविड् सूत्रेण अत्र आकारस्य लोपे ददति इति रूपं जायते। अत्र उभे अभ्यस्त सूत्रेण दद इति अंशस्य अभ्यस्त संज्ञा वर्तते। तथा भूतः अंगः यद् वर्तते अंगं वर्तते यद् दद इति। तस्मात् उत्तरं भवति शत् प्रत्यय शतः अति इति प्रत्ययः वर्तते। तदा उदितां श्रवणः न क्षम्यताम् तत्र अनेन नपुंसकस्य झलचः अत्र झलन्तत्वं वर्तते।
तत्र तकारस्य तथा सत्वात् तेन नपुंसकलिच इत्यनेन नुमः प्राप्ति भवति। अत्र अथवा पुल्लिंगे तावत् उदेचां श्रमस्थाने च धातुः सूत्रेण नुमः प्राप्ति भवति। अनेन निषिध्यते। तेन ददत् ददति ददतः ददत् ददति दधत् दधतौ दधतः इति भवति। एवं जक्षत् जक्षतौ जक्षतः जाग्रत् जाग्रतौ जाग्रतः कुत्रापि तत्र तावत् नुमः प्रवृत्ति न भवति। शतुः अनन्तरः ईकारः न विहितः विहोतस्यापि नुमः प्रतिषेधो विज्ञायते। अत्र विचारः अत्र कृतः वर्तते। शतुः अनन्तरः ईकारः न विहितः। शतुः अनन्तरः अत्र ईकारादेशः न भवति। कथमिति व्यवहितस्यापि नुमः प्रतिषेधो विज्ञायते। व्यवहितस्यापि अत्र नुमः प्रतिषेधो विज्ञायते इति तस्य कथनस्य। अनन्तरः ईकारः शत्रन्तस्य न विहितः तत्र तत् अनन्तरे इति यावद् विहितान्वेषणे नुमः नुमि पर्यवसानं जाते अर्थात् तत्र नुमः प्रवृत्ति भवति एवं रूपेण प्रतिपादितमत्र काशिकाकारेण। अस्तु तावत् भाष्ये पश्यामः कीदृशः विचारः। भाष्यकारः कथयति एतत्सूत्रं कस्य प्रतिषेधं विदधाति। कस्यायं प्रतिषेधः उच्यते नुमः प्रतिषेधः। नुमः तत्र प्रतिषेधं विदधाति। तन्नुमः ग्रहणं कर्तव्यं तर्हि तस्य नुमः ग्रहणं कर्तव्यं वा न वा कर्तव्यं किं करणीयं वा इति प्रश्नः जायते। उच्यते न कर्तव्यं। यतो हि नाभ्यस्ताच्छतुः इत्यत्र तु नुम् अस्त्येव न। अभ्यस्ता शतुः नुम् न इति कृत्वा अत्र नुमः ग्रहणं करणीयं स्यात्। उच्यते न कर्तव्यं। प्रकृतम् अनुवर्तते। अत्र प्रकृतात् प्रकरण प्राप्तात् सूत्रात् अनुवर्तते। तर्हि प्रश्नः भवति कस्मात् सूत्रात् अत्र नुमः अनुवृत्तिर्भवति। प्रकृते इत्युक्तं भवता। तदा उच्यते अत्र यत् सूत्रं वर्तते यस्मात् अत्र नुमः अनुवृत्तिः भवति तच्च सूत्रं वर्तते अत्र तावत् सूत्रमस्ति तत्र यतो हि अत्र नुमः प्रकरणमेव वर्तते। इतो नुम् धातोः तो इतो नुम् धातुः इत्यस्मादेव सूत्रात् ततः परेषु सर्वेषु सूत्रेषु तावत् नुमः अनुवृत्तिर्भवति। यथा शेमुचादीनाम् इति सूत्रं वर्तते। एवं वैव नस्जिमसोर झलि रतिझभो रचि नेट लिटि रधेः रभे रषभ लिटोः लभेश्च आगोयि उपात् प्रशंसायां न सुदुर्विभां केवलम् इति निषेध सूत्रं वर्तथापि नुमः इति प्रत्यवर्तते अत्र। एवं उदिचां सार्वनास्तने च धातोः इत्यस्मिन्नपि सूत्रे तस्य उजयोरे समासे अत्रापि नुमः प्रवृत्ति तत्र अनुवृत्तिर्भवति नपुंसकस्य झलजा इकोच विभक्तौ। एतेषु समेष्वपि सूत्रेषु इतो नुम् धातुः इत्यस्मादेव सूत्रात् नुमः अनुवर्तते। अत्रापि तस्मादेव सूत्रात् तत्र नुम् अनुवर्तते इति तात्पर्यं वर्तते। फलतः अत्र पृथक्तया नुम् ग्रहणस्य आवश्यकता नास्ति। क्व प्रकृतम् इतो नुम् धातुः इति वदत्यपि भाष्यकारः तद्वै अनेक ग्रहणेन व्यवच्छिन्नम् अशक्यम् अनुवर्तयितुम्। अनेक ग्रहणेन अत्र व्यवच्छिन्नम् अशक्यम् अनुवर्तयितुम्। इतो नुम् धातोः इति अत्र अनेक ग्रहणं तत्र वर्तते। अनेक ग्रहणस्य सत्वात् अत्र केवलं नुमः इत्यस्य अनुवृत्ति कथं भवितुमर्हेत्। अत्र व्यवच्छिन्नम् अशक्यम् अनुवर्तयितुम्। तदा उच्यते यदा एवं ब्रूते तर्हि सर्वनामस्थान इति वर्तते। सर्वनामस्थाने यत् प्राप्नोति तस्य प्रतिषेधः। सर्वनामस्थाने पर यत् प्राप्नोति तस्य प्रतिषेधः। तो इत्यं सर्वनामस्थाने च धातोः सूत्रेण अत्र सर्वनामस्थाने परे नुमः प्राप्ति भवति तस्य प्रतिषेधः स्यात्। तद्वै बहुतरकेण ग्रहणेन व्यवच्छिन्नम् अशक्यम् अनुवर्तम् तथापि तत्र उच्यते तत्र बहुतर
बहुतर्केण अत्र ग्रहणेन वर्तते, अर्थात अनेकेषां तत्रापि ग्रहणं वर्तते, तर्हि कथमत्रापि अनुवृत्तिः स्यात्? अत्र बहुतर्केण इत्यस्य किं तात्पर्यम्? अपि च एवं तर्हि सामस्थानि तु वर्तते इत्यस्य कथनस्य किं तात्पर्यं वर्तते? उच्यते अत्र उक्त्यां सर्वनामस्थाने धातुः इत्यतः सर्वनामस्थानं निषेध्य लक्षणार्थं यदा विज्ञायते तर्हि सर्वनामस्थाने यत् प्राप्नोति तद् अभ्यस्तात् चतुर्न भवति इति नुमः प्रतिषेधः अत्र सम्पद्यते। अत्र यद् वदति भाष्यकारः, अत्र तावत् बहुतर्केण ग्रहणेन व्यवच्छिन्नम् अशक्यम् अनुवर्तयितुम् इत्यस्य किं तात्पर्यम् इति विषये उच्यते। नुमागमः चतुर्भिः योगैः विच्छिन्नः, चतुर्भिः योगैः अत्र विच्छिन्नः भवति। तर्हि अत्र बहुतर्केण नुमागमः चतुर्भिः योगैः विच्छिन्नः, सर्वनामस्थानु पंचभिः इति प्रकर्ष प्रत्यय निर्देश इति तात्पर्यं वर्तते। तत्र तावत् बहुतर्केण ग्रहणेन व्यवच्छिन्नम् अशक्यम् अनुवर्तते। यदा तत्र पंचानां स्थितिः वर्तते, पंचभिः योगैः अत्र कथं विधानं स्यात्? यदा चतुर्भिः योगः अत्र तेषां तत्र कथितः वर्तते इति कृत्वा अत्र कथम अनुवर्तनं भवितुमर्हति इति कथनस्य आशयः। तदा उच्यते अथ इदानीं व्यवहितमपि शक्यते अनुवर्तयितुं। व्यवहितस्यापि यत्र अनुवर्तनं भवितुमर्हति, नुम एव अनुवर्त्यः इहार्थम् उत्तरार्थं च, अर्थात केवलं नुमः एव अनुवृत्तिः भवति, अन्यस्य कस्यचिदपि सर्वनामस्थानि प्रभृतेः अनुवृत्तिरत्र न जायते। किमर्थम्? इहार्थम् उत्तरार्थं च, अर्थात् नाभ्यस्ताच्छतु इति सूत्रस्यापि एतस्य प्रयोजनं वर्तते, एतस्मात् यत् उत्तरसूत्रं वर्तते तत्रापि प्रयोजनं वर्तते। तदा उच्यते इह चैव प्रतिषेधः सिद्धः भवति, किन्तु इह च आच्छिद्योर्नुम् इति नुम् ग्रहणं न कर्तव्यं भवति। यदा नुमः अनुवृत्तिः आच्छिद्योर्नुम् इत्यत्रापि अङ्गीक्रियते तर्हि सूत्रे नुमः ग्रहणस्य प्रत्याख्यानं भवति। अनेन किं ज्ञायते? अनेन इत्थं भवति यत् यस्य ग्रहणस्य यत्र प्रयोजनं वर्तते तत्रैव तस्य पदस्य तत्रानुवृत्तिर्भवति। आच्छीनद्योर् नुम् इति सूत्रे तस्य आवश्यकता नास्ति इति कृत्वा तत्र नानुवर्तते स्वरितत्व प्रतिज्ञाबलात्। अत इदितो नुम् धातु इति सूत्रे येषु सूत्रेषु अनुवृत्त्यर्थं तत्र स्वरितत्व प्रतिज्ञानं वर्तते, तेषु एव सूत्रेषु तस्य अनुवृत्तिर्भवति। तेन नाभ्यस्ताच्छतो इत्यत्र तु नुमः अनुवृत्तिर्भवति, किन्तु आच्छीनद्योर्नुम् इत्यत्र न भवति इति कृत्वा तत्र नुम् ग्रहणं सार्थकं जायते इति तत्र विचारस्य स्थितिः वर्तते। अस्तु, तावत् अग्रे तावत् सूत्रं वर्तते आच्छीनद्योर्नु इति सूत्रस्य अर्थं विदधाति तावत् काशिकाकारः कथयति अवर्णन्तात् अंगात् उत्तरस्य शतुः वा नुमागमः भवति शीनद्योः। अर्थात् अवर्णान्तं यदंगम ततः उत्तरं यत् उत्तरः उत्तरवर्ती यः शत्रि प्रत्ययः तस्मात् नुमागमः विकल्पेन भवति। कस्मिन् परे? शी इति परे नदी इति, अर्थात् गीं गीस् गीन् इति परे। तेन अत्र तुदति कुले, अत्र तुदत् शब्दः वर्तते। अत्र द्विवचने औ विभक्ति नपुंसकाचित् सूत्रेण औ इत्यस्थाने शी इति आदेशः। शी इत्यत्र अकारः भवति। अत्र शी इत्यस्य परे अत्र
तावत् अत्र तुद क्षम्यतां तत्र एवमस्ति तुद धातोः तावत् शत्रुप्रत्ययः शत्रुप्रत्ययस्य सार्वधातुकत्वात् अतः तुदा तत्र अत्र तुदादीनां शः इति सूत्रेण अत्र श इति भविष्यति तेन तुद अत् इति जायते अतः तुद इति अदन्तम् अवर्णान्तः भवति तत् अवर्णान्तात् अङ्गात् परः अत्र शत्रुप्रत्ययः तस्मात् शत्रुप्रत्ययात् अत्र परः भवति शी इति अतः अत्र नुमागमः विकल्पेन भवति यदा भवति तदा तुद तुदन् यतो हि तत्र तावत् तुद अत् इत्यवस्थायां तु गुणितपररूपे कृते तुदत् इति भवति अदन्तात् तस्मात् शत्रुप्रत्ययः वर्तते एव इति कृत्वा ततः नुमिसति तुदन्त इति इ इति भवति वर्णसम्मेलने तुदन्ति तो तुदन्ति तुदति कुले इति नुमागमा भावे रूपम नुमागमे सति तुदन्ति इति रूपं भवति तुदति तुदन्ति एवं तत्र यदा तत्र ङि प्रत्ययः भवति उगितस्य इति सूत्रेण तेन तुदति ब्राह्मणी तुदन्ति ब्राह्मणी इति उभयत्र वदाच्छिद्योर्नुमि सूत्रेण नुमिसति तुदति तुदन्ति याति कुले याति ब्राह्मणी यान्ति ब्राह्मणी करिष्यति कुले करिष्यन्ति कुले अत्र अत्रापि शत्रुप्रत्ययः वर्तते अत्र तत्र लिटः स्थाने भवति तेन करिष्यति कुले करिष्यन्ति कुले करिष्यति ब्राह्मणी करिष्यन्ति ब्राह्मणी प्रथमम् उदाहरणं तावत् शी इत्यस्य अपरम् उदाहरणं तावत् ङि इत्यस्य वर्तते अत्र अन्तरङ्गत्वात् एकादेशे कृते व्यपवर्गाभावात् अवर्णन्तात् अङ्गात् उत्तरस्य शतुः इति न युज्यते वक्तुम् उभयतः श्राणे नान्तादिवत् इत्यन्तादिवत् भावो नास्ति भूतपूर्वगत्या श्रेण्य वा अदति घ्नन्ति इत्येवम् आदिषु अतिप्रसंगः इति अत्र समाधिं केचिदाहुः शतुरवयवे शत्रुशब्दः वर्तते अवर्णन्तादङ्गात् उत्तरः यः शत्रवयवः इति किं तात्पर्यम् एतस्य काशिकाग्रन्थस्य तात्पर्यम् एवमस्ति यदा तुद अत् इति अवस्था तुद अत् इति अवस्था वर्तते अत्र अतोगणितपरूपस्य प्राप्तिर्वर्तते यदा अतोगणितपरूपस्य प्राप्तिः स्यात् तर्हि अत्र अदन्तात् अङ्गात् शत्रुप्रत्ययस्य प्रतीतिः कथं भवितुमर्हति व्यपवर्गाभावात् अवर्णान्तात् अङ्गात् उत्तरस्य शतुः इति एवं रूपेण वक्तुं न शक्यते कथमिति यतो हि तुद इति भागस्य अत्र प्रकृतित्वम् आश्रणीयम् शवन्तम् आदाय शान्तम् आदाय शप्रत्यान्तम् आदाय अथ च शत्रुप्रत्ययति अङ्गम् इति स्वीकरणीयम् तुद इति भागे अत्र पररूपो जात ततः परस्य शतुः इति स्थितिः भवति यदान्तादिवच् तत्र शत्रुप्रत्ययत्वं तत्र अङ्गीक्रियते तर्हि प्रत्ययत्वधर्मः प्रकृतित्वधर्मः उभयोः एक कालावच्छेदेनैव युगपत् तत्र न तत्र आरोपयितुं शक्यते कथमिति उभयतः श्रवणे नान्तादिवच् इति तस्य जाग्रत्वात् तेन किं करणीयम् तदा उच्यते भूतपूर्वगत्याश्रयणे वा अत्र भूत अर्थात् पूर्वरूपात् पूर्वं तत्र अत् इत्यवस्थायाम् अदन्तत्वं अवर्णान्तत्वं वर्तते अद अ इत्यत्र ततः परः शत्रु इति वर्तते इति कृत्वा तादृशं स्वरूपम् आदाय यत्र कार्यं क्रियते तेन अदति घ्नन्ति इत्येवादिषु तर्हि अतिप्रसंगः स्यात् भूतपूर्वगति तत्रापि भवितुमर्हति तो अत्र किं समाधानम् उच्यते अत्र समाधिं केचिदाहुः केचन अत्र विषये समाधानं कुर्वन्ति शतुः अवयवे शत्रुशब्दः वर्तते अत्र शत्रुप्रत्ययः शत्रुप्रत्ययस्य अवयवे वर्तते तेन अवर्णान्तात् अङ्गात् परस्य शतुः अर्थात् शत्रुवायवः यः तकारः वर्तते
तत्र भवति अवर्णान्तङ्गात् परः उत्तरः यः शत्रिवा अवयवः तकारः तद् विषये तत्र नुमागमः भवति तेन अत्र कार्यं भवितुमर्हति इति कस्यचित् समाधानं वर्तते। केचन भिन्नतया समाधानं कुर्वन्ति। आत् इत्यनेन शी नद्यौ एव विशेष्येते। अवर्णन्तात् अङ्गात् उत्तरे ये शी नद्यौ तयोः परतः शतरन्तस्य नुम् भवति इति अर्थः भवति सूत्रस्य। आत् इत्यनेन शी नद्योः एव विशेषणं जायते। अर्थात् आत् शी नद्योः इत्यत्र अवर्णान्तात् शी नद्योः परयोः तत्र अवर्णान्तात् उत्तरे ये शी नद्यौ तयोः परतः शत्रन्तस्य नुम् भवति इत्यर्थः स्वीक्रियते। तर्हि अवर्णान्तम् अङ्गं भवति कथमिति अवर्णान्ततः भवति तत्र अवर्णान्तात् अङ्गात् उत्तरे ये शी नद्यौ तयोः परतः शत्रन्तम्। तो अवर्णान्त अङ्गं भवति यदा तु द शत्रि औ इत्यवस्थायाम् अवर्णान्तात् अङ्गं भवति। तत्रापि एका विप्रतिपत्तिः आयाति। कथमिति तत्र येन नाव्यवधानं तेन व्यवहिते वचन प्रामाण्यात् तकारेणैव व्यवधानम् आश्रयिष्यते। तात्पर्यम् इत्थं भवति अत्र शी नद्योः इति सप्तम्यन्तत्वम्। तर्हि सप्तम्यन्ताव्यवहित पूर्वपदस्य कार्यं भवति। अत्र सप्तम्यन्तत्वं शी नद्योः तथा व्यवहित परत्वस्य तत्र तावत् अदन्तत्वम् अस्त्येव नहि अवर्णान्तत्वम्। तर्हि कथम् अत्र भवितुमर्हेत् इति अत्र प्रश्नः भवति। तदा उच्यते येन नाव्यवधानं तेन व्यवहितेऽपि इति वचनस्य सत्त्वात् अत्र शत्रुप्रत्ययस्य नुमः उद्देश्यत्वात् तस्य व्यवधाने सत्यपि यदि अवर्णान्तात् परं शी नद्योः इति स्थितिः भवति इति कृत्वा अत्र तकारेण केवलं तकारेणैव व्यवधानम् आश्रयिष्यते अन्यस्य नाश्रियते। फलतः अवर्णान्तत्वम् अत्र भवति यन्तादिवचिति यन्तवद्भावेन। ततः शी नद्योः परयोः अत्र तकारस्य व्यवधाने सत्यपि अत्र तदव्यवहितस्य परयोः अत्र शतः अत्र नुमागमः भवति इति तात्पर्यं वर्तते। आदिति किं कुर्वति सुन्वति अत्र तु नास्ति। शी नद्योः इति किं तुदतां नुदताम् अत्र शी नदी इत्येव अत्रापि न भवति। एवं रूपेण भूयान् विचारः अत्र कथितः वर्तते काशिकाग्रन्थे। अत्र तावत् वयं भाष्यग्रन्थं पश्यामः। इह कस्मान् न भवति अदति घ्नति लुनति पुनति अत्रापि स्यात्। अदति अत्र अधातुः अत्र शत्रुप्रत्ययः। घ्नति इत्यत्रापि तथैव वर्तते। लुनति इत्यत्र वर्तते। पुनति इति वर्तते। लु छेदने धातुः वर्तते शत्रुप्रत्ययः। अत्र क्रादिभ्याश्ना इति श्ना भवति। नाघटकस्य आकारस्य लोपे लुनत् इ अत्र भवति द्वितीयैकवचने। तत्र प्रथमा द्विवचने द्वितीया द्विवचने इति अत्र आम प्रत्यय क्षमतां तत्र औ प्रत्यय तस्स्थाने शी इति आदेशः नपुंसकवाचक सूत्रेण तेन अदत् इ हान तत्र घ्नत इ लुनत् इ पुनत् इ इत्यवस्थायाम् अत्र अदति घ्नति लुनति पुनति भवति। अत्रापि अत्र शी परे वर्तते। अत्र भूतपूर्व अदन्तत्वम् आदाय तकार व्यवधानेपि अत्र अदन्तत्वं वर्तते। तर्हि अत्रापि तत्र नुमः प्राप्तिः कथं न भवति। नुमः विधानं कथं न भवति। उच्यते लोपे कृते अवर्णाभावात्। यतो हि अत्र अधिप्रतिभ्यः शपः इति सूत्रेण अदति घ्नति इत्यत्र आकारस्य शपरूपस्य आकारस्य लोपः भवति। लुनति पुनति अत्र यः आकारः वर्तते दीर्घाकारः श्ना घटकः आकारः तस्यापि लोपः भवति। तर्हि लोपे सति अवर्णाभावात् तत्र कार्यं प्रवर्तते। किं तर्हि अस्मिन् योगे उदाहरणं
उदाहरणं किं स्यात्? याति यान्ति इति उदाहरणं भवति। एकादेशे व्यपवर्गाभावात् अत्र उच्यते यदा एकादेशः भवति तर्हि व्यपवर्गात् अर्थात् पृथक् स्वरूपस्य तत्र अभानात्। अत्रापि एकादेशे व्यपवर्गाभावात् न प्राप्नोति, अत्रापि तथा नास्ति। अतः अत्रापि कथं स्यात्? व्यपवर्गाभावः वर्तते, पृथक् पृथक्त्वं तत्र न वर्तते। उच्यते अन्तादिभावेन व्यपवर्गः तत्र सिद्ध्यति। तर्हि अन्तादिवचनेन प्रकृतित्वम् अन्तादिवचनेन प्रत्ययत्वम् उभयो ग्रहणं कथं कर्तुं शक्यते? उभयता आश्रयणेन अन्तादिवत् इति तत्र स्थितिः वर्तते। उच्यते नोभयतः आश्रयः करिष्यते। अर्थ केवलं प्रकृतित्वम् एव साध्यते, प्रत्ययत्वं न साध्यते। तर्हि कथं स्यात्? उच्यते नैवं विज्ञाते वर्णन्ता शतुः नुम् भवति। एवं तु एवं भूतः अर्थः तु न अङ्गीक्रियते। तर्हि कथं भूतः अर्थः एतस्य सूत्रस्य अङ्गीक्रियते? अवर्णान्नुम् भवति तच्चेत् अवर्णं शतुः अनन्तरम्, तच्चेत् अवर्णं शतुः अनन्तरम् इति। अवर्णात् नुम् भवति किन्तु तच्चेत् अवर्णं शतुः अनन्तरम्, शतुः अनन्तरम् अव्यवहितं स्यात्। तो शतुः अव्यवहितं यत्र भवति तत्र नुम् भवति, अन्यत्र न भवति। एवं रूपेण एतस्य सूत्रस्य विचारः भाष्ये समागतः। अग्रे तावत् सूत्रं वर्तते शप् शनोर् नित्यम्। अर्थात् शप् शन इत्येतयोः शतुः शी नद्योः परतः नित्यं नुमागमः भवति। अर्थात् शप् प्रत्ययः यत्र वर्तते, शन प्रत्ययः यत्र वर्तते धातोः तिङि तत्र शत्रि प्रत्यये परे, तो एतयोः यः शत्रि प्रत्ययः तस्मात् नुमागमः भवति शी नद्योः परतः, नित्यं नुमागमः भवति। यथा पच धातु, पचति इति पचन्, अत्र पच धातु अत्र शत्रि प्रत्ययः, शत्रि इत्यत्र अनुबन्धलोपे अत् इति अवशिष्यते। तस्य सार्वधातुकत्वात् तत्र कर्तृशब्देन शप् प्रत्ययः, तत्रापि अनुबन्धलोपे तत्र आकारः अवशिष्यते। न पच अत् इत्यवस्थायां नपुंसकलिङ्गे तावत् अत्र द्विवचने अविभक्तौ सत्यां तस्य स नपुंसकाच्च इति सूत्रेण शी इति आदेशे पचत इ इत्यवस्थायां शप् शनोर् इति सूत्रं प्रवर्तते। अनेन नुमागमः भवति, अनुबन्धलोपे पचन्त इ इत्यवस्था भवति। अत्र वर्णसम्मेलने पचन्ति ब्राह्मणी, एवमेव दिव्यन्ति कूले, कुले दिव्यन्ति ब्राह्मणी, शिव्यन्ति कूले शिव्यन्ति ब्राह्मणी। अत्र पचन्ति ब्राह्मणी इति प्रयोगः अत्र उक्तसूत्रेण कृतस्य ङीपः वर्तते। दिव्यन्ति कुले इति शी इत्यस्य, दिव्यन्ति ब्राह्मणी इति ङीपः, शिव्यन्ति कूले इति तत्र तावत् शी इत्यस्य, शिव्यन्ति ब्राह्मणी इति तावत् ङीप् प्रत्ययान्तस्य एतत् उदाहरणानि एतानि सन्ति। इत्थम् अत्र विवेचितम्। अत्र नित्यग्रहण विषये अत्र उच्यते नित्यग्रहणं वा इत्यस्य अधिकारस्य निवृत्त्यर्थम्। यतोहि तत्र इतः पूर्वं यत् सूत्रं वर्तते वा नपुंसकस्य, तो वा नपुंसकस्य इति सूत्रेण वा इत्यस्य अनुवृत्तिर्भवति। सा अनुवृत्तिः शप् शनोर् नित्यम् इत्यत्र न भवेत्, तद्वारणार्थम् अत्र नित्यग्रहणं कृतं वर्तते। इहारम्भ सामर्थ्यात् नित्यम् उत्तरत्र विकल्पः एव आशंकेत इति तात्पर्यम्। तो इत्थम् एतत् सूत्रस्य विचारः अत्र काशिका ग्रन्थे वर्तते। भाष्यकारः अपि केवलं नित्यग्रहण विषये चिन्तयति। नित्यग्रहणं किमर्थं विभाषामाभूत् नैतदस्य पूर्वं सिद्धः अत्र पूर्वेणैव, तत्र आरम्भ सामर्थ्यात् नित्यः विधिर्भविष्यति। अर्थात् शप् शनोर् नित्यम् इत्यस्य आवश्यकता एव नास्ति। आच्छिदर्ण्योम् इति सूत्रेणैव अत्र स्यात्। किमर्थम् एतत् सूत्रं पृथक्तया आरब्धं वर्तते? तद् एतत् सूत्रं आरब्धं तत्र आरम्भ सामर्थ्यात् नित्यः विधिर्भवति, नित्यविधि विध्यर्थम् अत्र एतत् सूत्रं वर्तते। तदेतत् नित्यग्रहणं सान्यासिकं तिष्ठतु तावत्। सान्यासिकम् इत्यस्य किं तात्पर्यं? सान्यासिकं तिष्ठतु इति वदति। तत्र सान्यासिकं तिष्ठतु तावत् इत्युक्तं वर्तते। अत्र शप् शनोर् नित्यम् इति सूत्रे सान्यासिकं अर्थात् केवलं स्थापनार्थं यद् तेन रूपेण
नित्यमेव विधिस्य नित्यः एव विधिः स्यात् तत्र वैकल्पिका न स्यात् इति कृत्वा नित्यग्रहणम् अत्र सान्यासिकम् अत्र कथितं वर्तते। अस्तु तावत् अग्रे तावत् सूत्रं वर्तते सावनडुहः। सावनडुहः इति सूत्रविषये तावत् काशिकाकारः कथयति सुप्रत्यये परे अनडुहः अङ्गस्य नुमागमा भवति अनड्वान् इति रूपं वर्तते। अत्र चतुरण्डुहो रामदाता इति सूत्रेण आम् भवति आम् इति भवति। अनन्तरं सावनडुहः इति नुम् भवति तेन अनड्वान् ह इति भवति स्वादिकारे कृते अनड्वान् इति जायते। हे अनड्वान् अत्रापि नुमागमः भवति। अत्र केचित् आत् इत्यधिकारात् आममोः कृतयोः नुमं कुर्वन्ति। अत्र केचित् अत्र आच्छिन्नद्योर् नुम् इत्यस्मात् अत्र आत् इत्यस्य अनुवृत्तिम् इच्छन्ति। तेन अवर्णान्तात् इत्यस्य अधिकारस्तत्वात् आमः परस्य एवं अमामोः कृतयोः अर्थात आम इत्यागमस्य अम इत्यागमस्य आम इति तावत् चतुरण्डुहो रामदेति सूत्रेण आमि कृते आम इत्यत्र अम सम्बुद्धो इत्यनेन आमि कृते सम्बुद्धि विषये तेन अमामोः कृतयोः नुमं कुर्वन्ति। तेन नुमा अमामौ न बाध्यते अर्थात नुम इत्यनेन आम आगमस्य अम आगमस्य बाधा न भवति। आमभ्यां च नुम् अर्थात सति आमि अमि च कृते अत्र नुमागमः भवति इति केचन एतस्य विचारं तत्र कथयन्ति। अपरे तु सत्यपि सामान्य विशेषत्वे आममोर्नुमश्च समावेशम् इच्छन्ति न तु बाध्यबाधक भावम् अर्थात पूर्वम् आम भवति सम्बुद्धौ अमिति भवति अनन्तरं नुमागमः भवति। अतः अत्र उभयोः समावेशः इसलिए अत्र बाध्यबाधक भावो नास्ति। यथा चिचीषति इत्यादिषु दीर्घत्व दुर्वचनयोः अत्र समावेशः भवति तत्र बाध्यबाधक भावो नास्ति तथा अत्रापि बोध्यम्। इत्थं सावनडुहः इति सूत्रविषये काशिकाकारः स्वीयं विचारं तत्र प्रकटितवान्। भाष्यकारः उपरि एतद्विषये अत्र विचारयति। स कथयति अनुडः सावां प्रतिषेधो नुमः अनवकाशत्वात्। किं तात्पर्यमित्र अनुडुहः सौ आम प्रतिषेधः अनुडुः शब्दात् सुविभक्तौ परे आम इति आगमस्य प्रतिषेधः वक्तव्यः। किमर्थं नुमः अनवकाशत्वात्। यतो सावनडुहः इति सूत्रेण नुमः अनवकाशः अनवकाशत्वात् अत्र वादत्वात् आम इति आगमं तत्र तस्य बाधं करिष्यति। उच्यते अनुडुहः सौ आम प्रतिषेधः प्राप्नोति। किं कारणं नुमः अनवकाशात् अनवकाशो हि नुम् आमं बाधते अपादत्वात् तत्र बाधनं करिष्यति। उच्यते एवं तु नास्ति। न वा अवर्णोपधस्य नुम् वचनात् अतः एवं न भवति। कथं नुम् कथं भवति अवर्णोपधस्य नुम् भवति तत्र उभयोः अथ च तत्र कृतेपि आमितस्य सिद्धिः स्यात्। न वा एष दोषः। किं कारणम् अवर्णोपधस्य नुम् वचनात् अवर्णोपधस्य नुमं वक्ष्यामि तत् अवर्णग्रहणं करणीयम्। तत्र अवर्ण इति विषये न केवलं ह्रस्वकारः दीर्घकारः प्लुतकारः सर्वेषाम् अपि ग्रहणं स्यात्। तर्हि एवं उच्यते तर्हि अवर्णग्रहणम् अत्र सूत्रे करणीयम्। अवर्णोपधस्य नुम् वचनात् इति भवान् कथयति। उच्यते तस्य आवश्यकता एव नास्ति न कर्तव्यं। प्रकृतम् अनुवर्तते प्रकरणादेव अनुवर्तते। क्व प्रकृतम् आच्छी नद्योर्नुमिति सूत्रात् आत् इति वर्तते। यदि तत् अनुवर्तते अनुडुः यावन्ति अवर्णानि सर्वेभ्यः परः नुम् प्राप्नोति। उच्यते नैष दोषः। मिदचोन्त्यात् परः इत्यनेन यत् सर्वान्त्यम् अवर्णम् तस्मात् परः एव भविष्यति अन्यत्र न भविष्यति। तर्हि भवतु न अत्र तत्र आमि कृते पुनः नुमः विधानं कथं स्यात्।
पुनः प्रसंग विज्ञान अथवा पुनः प्रसंगात् नुमिकृते आम भविष्यति। अत्र आमं प्रबाध्य पुनः पूर्वं नुमः विधानम् अनन्तरं तत्र पुनः प्रसंगे विद्यात् आम इत्यस्य स्वरूपं स्यात्। तदा उच्यते यथात्वादिषु दुर्वचनम् यथा ग्लैहर्षक्षये म्लै म्लाने इति धातु वर्तते। अत्र ग्लै धातोः म्लै धातोः अत्र किं भवति? अत्र लिट् लकारः ताप् प्रत्ययः लिटस्तजयोरेस् रेच् इति सूत्रेण एष् इति भवति। तेन ग्ला ए म्ला ए इति जायते। अत्र द्वितीयस्यापि प्राप्तिः वर्तते। एवं ग्लै मै तो ग्लै धातुः वर्तते म्लै आत्मस्यापि प्राप्तिर्वर्तते। कस्य विधानं स्यात्? आत्मस्य वा अथवा अत्र द्वित्वस्य वा विधानं स्यात्। अत्र किं जायते? अत्र पूर्वं तावत् आत्मं प्रवर्तते अनन्तरं द्वित्वं तेन जगले मगले इति सिद्ध्यति। एवं यज धातुः वर्तते। अत्रापि पूर्वं संप्रसारणस्य प्राप्तिर्वर्तते द्वित्वस्य प्राप्तिः वर्तते। तो पूर्वं संप्रसारणं प्रवर्तते अनन्तरं द्वित्वं प्रवर्तते। तेन ईजतुः ईजि इयाज् ईजतुः ईजि इति भवति। कृतेषु पुनः प्रसंगात् द्विर्वचनं भवत्येव एवं अत्रापि नुम् कृते आम भविष्यति। उच्यते भवतः कथनं तु भवतु नाम उच्यते, किन्तु एषः विचारः युक्तसंगतः नास्ति। नैष युक्तः परिहारः। विप्रतिषेधे पुनः प्रसंगे विप्रतिषेधः द्वयोः सावकाशयोः भवति। तत्र विप्रतिषेधः कुत्र भवति? विप्रतिषेधे पुनः प्रसंगस्य कदा भवति? यतोहि विप्रतिषेधः द्वयोः सावकाशयोः भवति। यह पुनः अनवकाशः नुम् आमं बाधते। अत्र नुम् कथं भूतः? अनवकाशः वर्तते। अनवकाशः नुम् आमं बाधते। तर्हि किं करणीयम्? एवं तर्हि वृत्तान्तादेश परिहारः प्रस्थितः। वृत्तान्तादेश अर्थात प्रसंगः वृत्तान्तः वृत्तान्तः प्रसंगः अर्थात पूर्व कथित प्रसंगा तत्र समाधानं करणीयम्। तत्र किं करणीयम् अत एतत् विषये अत्र चिन्त्यते। तदा एतद् विषये अत्र वृत्तान्तादेश परिहारः प्रस्थितः अर्थात वृत्तान्तात् एषः परिहारः अत्र प्रस्थितः कथितः वर्तते। तद्विषये किं करणीयम्? कस्मात् वृत्तान्तात् कस्मात् वृत्तान्तात् भवति? इदम् अयं चोद्यो भवति, पठनीयो भवति। अनडुहः सौ आम प्रतिषेधः नुमः अवकाशत्वात्। अनडुहः इत्यत्र सौ परे आम प्रतिषेधः भवति नुमः अनवकाशत्वात् इति तस्य परिहारः। नवा अवर्णोपधस्य नुम् वचनात् तथा वदति। यतोहि तथा परिहारः न भवितुमर्हति। कथमिति? अत्र आमिकृतेपि अत्र अवर्णोपधत्वं न नश्यति। नवा अवर्णोपधस्य वचनात् ततः अयं चोद्यः भवति। यत्र तर्हि अवर्णं प्रकरणं नास्ति तत्र ये आमा नुमः बाधनं प्राप्नोति बहुवनड्वाहि ब्राह्मण कुलानि इत्यत्र ततः उत्तर कालम इदं पठितं पुनः प्रसंग विज्ञानद्वा सिद्धमिति। तात्पर्यम् एतत् वर्तते अत्र यथा प्रसंगं तथा क्रियते इति। वृत्तान्तः इत्यस्य प्रसंगः वृत्तान्तात् अर्थात् प्रसंगादेव एष परिहारः अत्र कृतः। कस्मात् वृत्तान्तात् तस्य विषये उक्तं यत्र अनुडुः इत्यत्र आमः प्राप्तिर्भवति नुमः प्राप्तिर्भवति। अत्र नुम् क्रियते। नुमि सति किं भवति? अनडुन हा इति भवति। अनन्तरम् आम क्रियते। तर्हि आमः अत्र डु इत्यस्य अनन्तरम् आमः प्रवृत्तिस्य अनड्वान् ह इति भवति।
तर्हि अनड्वानः इति तत्र सति हकारस्य संयोगान्तलोपे अत्र अनड्वान् इति रूपस्य सिद्धि तत्रापि भवितुमर्हति। अनेन किमायाति अत्रापि अत्र आमः प्रवृत्ति भवति, नुमः प्रवृत्ति भवति। अत्र नुमा तत्र आम बाधते, फलतः पूर्वं नुमः प्रवृत्ति भवति, अनन्तरम् आमः प्रवृत्ति भवति। तेन अनड्वान् इत्यादि रूपाणि अनड्वाङ्हि ब्राह्मणकुलानि इत्यस्य सिद्धं भवति। तथा उत्तरकालविदं पठितं भवति, पुनः प्रसङ्गानद्वा सिद्धम्। अर्थात् यद्यपि अत्र नुमा तत्र आम बाधितः वर्तते, तथापि पुनः तस्य प्राप्तिश्चेत् भवति तर्हि तद् भवितुमर्हति इति पुनः प्रसङ्गविज्ञानात् सिद्धम् इत्यस्य तात्पर्यम्। फलतः अत्र पुनः आमीकृते सति एतस्य सिद्धिः भवितुमर्हेत् इति भगवतः भाष्यकारस्य तात्पर्यम्। अतएव अत्र कथयत्यपि कैयटः कथयति पुनः प्रसङ्गविज्ञानात् वा इति प्रतीकमादाय चार्थे वा शब्दः। अत्र प्रसङ्गविज्ञानात् वा इत्यत्र या वा शब्दः स चकारार्थे समुच्चयार्थे वर्तते। बहु अनड्वाङ्हि परत्वात् आमीकृते पुनः प्रसङ्गविज्ञानात् नपुंसकस्य तत्र नुमा आमं बाधते, नुम आमं बाधते, नुम तत्र आमं बाधते इति कृत्वा पूर्वं नुम भवति अनन्तरम् आम भवति, तत्र प्रयोगः सिद्ध्यति। एवं तर्हि एवं अत्र पुनः प्रसङ्गविज्ञान नपुंसकस्य झलचः इति नुम क्रियते इति एतस्य वाक्यस्य तात्पर्यम्। भाष्यकारस्तावत् न्याय व्युत्पादनार्थं विकल्पार्थं वा शब्दं व्याख्याय दूषयित्वा समुच्चार्थमेव एतस्य पुनः प्रसङ्गाद् वा इति इत्यस्य तत्र व्याख्यानं कृतवान्। वृत्तान्तात् इत्यत्र प्रसङ्गः वृत्तान्तः, वृत्तान्त शब्दस्य प्रसङ्गः इत्यर्थः। अर्थात् पूर्वकथित प्रसङ्गानुसारेण अत्र समाधानः परिहारः करणीयः इत्यर्थः इत्यस्य तात्पर्यं भवति। अथवा वृत्तः अतिक्रान्तः इति वृत्तान्तः, प्रबन्धः चोद्यम समाधान लक्षण, यथा पूर्वं यादृशं समाधानं जातं तादृशम् एव समाधानम् अत्रापि अपेक्षितम्। तदन्ते व्यवस्थितं यच्चोद्यं तद उपचारात् वृत्तान्त शब्दवाच्यं तस्मात् वृत्तान्तात् इत्येवं तस्यापि तात्पर्यमाह कैयटः इति अत्रापि तथैव वर्तते। अत्र नागेशभट्टोऽपि प्रकृतिचोद्य परिहारे कृते बहुवनड्वांस इत्यत्र कथमिति यच्चोद्यं तस्मात् हेतोरयं परिहारः। अर्थात् अड्वाहि इत्यत्र यादृशं समाधानम् अपेक्षितं तादृशमेव बहुवनड्वाहि इत्यत्र तथैव समाधानम् अत्रापि अपेक्षितम्। एवं रूपेण एतत् इमं भाष्यग्रन्थं व्याख्यातवान् नागेशोऽपि कैयटश्चापि। अस्तु तावत्। अपरं सूत्रं वर्तते दिव औत् इति। दिव औत् इति सूत्रविषये तावत् विचारयति काशिकाकारः। दिव इत्येतस्य सौ परतः औत् इति अयम् आदेशः भवति इत्यौ। अर्थात् दिवः वकारस्य औकारः भवति सुविभक्तौ परे। दिवीति प्रातिपदिकम् अस्ति। कथं भूतं तत् निरनुबन्धकं, तत्र कश्चन अनुबन्धः नास्ति, किन्तु दिव धातुः यः वर्तते सः सानुबन्धकः वर्तते, स इह न गृह्यते। अतः निरनुबन्धग्रहणेन सानुबन्धकस्य ग्रहणम् इति कृत्वा दिव इति पदेन प्रातिपदिकस्यैव ग्रहणं भवति, निरनुबन्धकस्य, सानुबन्धकस्य धातुर्ग्रहणं न भवति। यतोहि धातु तत्र दिवु क्रीडा विजिगीषेण दिव इति उदितः वर्तते, प्रातिपदिकं दिव इति तत्र निरनुबन्धकं वर्तते इति रीत्या अत्र समाधानम् अत्र अपेक्षितं। तेन अक्षद्युः इत्यत्र तस्य अर्थात् धातोः ग्रहणं न भवति इत्येवं प्रतिपादितं वर्तते। अत्र भाष्यकारः किं प्रतिपादयति? दिव औत्ते धातु प्रतिषेधः, स एव प्रसङ्गः। अर्थात् दिव औति सूत्रेण दिवः औत् विधान विषये दिविति पदेन धातोः ग्रहणं न करणीयम्, अर्थात् धातोः प्रतिषेधः वक्तव्यः।
दिवा उते धातोः प्रतिषेधः वक्तव्यः अक्षद्युः तेन च अक्षैर्दीव्यति इति अक्षद्युः इति भवति। कथमत्र स्यात् अत्र अधातु इति वक्तव्यं वा नो नहि वक्तव्यं। कथम् अधात्वधिकारात् सिद्धम् अधातोः इति अधिकारः अत्र वर्तते। सर्वनामस्थाने चा धातोः इति अधातोः इति उक्तं वर्तते। क्व प्रकृतम् उत्तमं सर्वस्थाने धातु इति उक्तं वर्तते। तो अधात्वधिकारात् अत्र सिद्धमिति चेत् नपुंसके दोषः नपुंसके तत्र दोषः स्यात् तत्र न भवितुमर्हति। उच्यते अधात्वधिकारात् सिद्धमितं चेत् नपुंसके दोषः भवति काष्ठतङ्क्षी कूटतङ्क्षी कुत्र उच्यते नपुंसकजलजः अधातुरिति प्रतिषेधः प्राप्नोति। अधातुः तत्र प्रतिषेधः प्राप्नोति धातु भिन्न विषय धातु विषय तत्र नुमागमः न स्यात् इत्यपि समाधानम् अत्र कृतम्। अग्रे तावत् उच्यते उक्तं वा अत्र पूर्वमेव कथितं वर्तते। किं कथितं वर्तते अननुबन्धग्रहणे नसानुबन्धकस्य अर्थात् तत्र दिव औत् इत्यत्र दिव इति निरनुबन्धकं प्रातिपदिकं दृश्यते। दिवु इति सानुबन्धकः धातुः अतः अननुबन्धग्रहणे सानुबन्धकस्य ग्रहणं न भवति इति परिभाषया अत्र दिविति पदेन प्रातिपदिकस्य निरुबन्धकस्य ग्रहणं भवति सानुबन्धकस्य दिवु इति धातोः ग्रहणं न भविष्यति अथवा संबंधम अनुवर्तिष्यते। अर्थात उगिदिचाम इत्यनेन दिव औत् इत्यत्र तु अधातु इत्यस्य वर्तते तेन धातु भिन्नस्यैव दिवाः ग्रहणम् अत्र भवेत् अन्यस्य न भवेत् इति कृत्वा अत्र समाधानम् एवं रूपेण अत्र भगवता भाष्यकारेण प्रस्तुतं तत् अतीव समीचीनम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।